श्रीगुरुभ्यो नमः। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। తంత్రోక్త రాత్రి సూక్తం మొదటి శ్లోకం. బ్రహ్మోవాచ. బ్రహ్మోవాచ. విశ్వేశ్వరీం జగద్ధాత్రీం. విశ్వేశ్వరీం జగద్ధాత్రీం. విశ్వేశ్వరీం జగద్ధాత్రీం. స్థితి సంహారకారిణీం. స్థితి సంహారకారిణీం. స్థితి సంహారకారిణీం. స్తౌమి నిద్రాం భగవతీం. స్తౌమి నిద్రాం భగవతీం. స్తౌమి నిద్రాం భగవతీం. విష్ణోరతులతేజసః. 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 విశ్వేశ్వరీం జగద్ధాత్రీం. విశ్వేశ్వరీం జగద్ధాత్రీం. విశ్వేశ్వరీం జగద్ధాత్రీం. స్థితి సంహారకారిణీం. స్థితి సంహారకారిణీం. స్థితి సంహారకారిణీం. స్తౌమి నిద్రాం భగవతీం. స్తౌమి నిద్రాం భగవతీం. స్తౌమి నిద్రాం భగవతీం. విష్ణోరతులతేజసః. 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 విశ్వేశ్వరీం జగద్ధాత్రీం స్థితి సంహారకారిణీం. విశ్వేశ్వరీం జగద్ధాత్రీం స్థితి సంహారకారిణీం. విశ్వేశ్వరీం జగద్ధాత్రీం స్థితి సంహారకారిణీం. స్తౌమి నిద్రాం భగవతీం విష్ణోరతులతేజసః. స్తౌమి నిద్రాం భగవతీం విష్ణోరతులతేజసః. స్తౌమి నిద్రాం భగవతీం విష్ణోరతులతేజసః. విశ్వేశ్వరీం జగద్ధాత్రీం స్థితి సంహారకారిణీం. విశ్వేశ్వరీం జగద్ధాత్రీం స్థితి సంహారకారిణీం. విశ్వేశ్వరీం జగద్ధాత్రీం స్థితి సంహారకారిణీం. స్తౌమి నిద్రాం భగవతీం విష్ణోరతులతేజసః. స్తౌమి నిద్రాం భగవతీం విష్ణోరతులతేజసః. స్తౌమి నిద్రాం భగవతీం విష్ణోరతులతేజసః. విశ్వేశ్వరీం జగద్ధాత్రీం స్థితి సంహారకారిణీం స్తౌమి నిద్రాం భగవతీం విష్ణోరతులతేజసః. విశ్వేశ్వరీం జగద్ధాత్రీం స్థితి సంహారకారిణీం. స్తౌమి నిద్రాం భగవతీం విష్ణోరతులతేజసః. విశ్వేశ్వరీం జగద్ధాత్రీం స్థితి సంహారకారిణీం. స్తౌమి నిద్రాం భగవతీం విష్ణోరతులతేజసః. త్వం స్వాహా త్వం స్వధా త్వం హి. త్వం స్వాహా త్వం స్వధా త్వం హి. త్వం స్వాహా త్వం స్వధా త్వం హి. వషట్కారస్వరాత్మికా. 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 సుధా త్వమక్షరే నిత్యే. సుధా త్వమక్షరే నిత్యే. సుధా త్వమక్షరే నిత్యే. त्रिधा मात्रात्मिका स्थिता। त्रिधा मात्रात्मिका स्थिता। त्रिधा मात्रात्मिका स्थिता। त्वं स्वाहा त्वं स्वधा त्वं हि। त्वं स्वाहा त्वं स्वधा त्वं हि। त्वं स्वाहा त्वं स्वधा त्वं हि। वषट्कारस्वरात्मिका। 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 सुधा त्वमक्षरे नित्ये। सुधा त्वमक्षरे नित्ये। सुधा त्वमक्षरे नित्ये। त्रिधा मात्रात्मिका स्थिता। त्रिधा मात्रात्मिका स्थिता। त्रिधा मात्रात्मिका स्थिता। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका। सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता। सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता। सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका। सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता। सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता। सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका। सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका। सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका। सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता। अर्धमात्रा स्थिता नित्या। अर्धमात्रा स्थिता नित्या। अर्धमात्रा स्थिता नित्या। यानुच्चार्या विशेषतः। यानुच्चार्या विशेषतः। यानुच्चार्या विशेषतः। त्वमेव संध्या गायत्री। त्वमेव संध्या गायत्री। त्वमेव संध्या गायत्री। त्वं देवी जननी परा। त्वं देवी जननी परा। त्वं देवी जननी परा। अर्धमात्रा स्थिता नित्या। अर्धमात्रा स्थिता नित्या। अर्धमात्रा स्थिता नित्या। यानुच्चार्या विशेषतः। यानुच्चार्या विशेषतः। यानुच्चार्या विशेषतः। त्वमेव संध्या गायत्री। त्वमेव संध्या गायत्री। त्वमेव सन्ध्या गायत्री। त्वं देवी जननी परा। त्वं देवी जननी परा। त्वं देवी जननी परा। अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा। त्वमेव சந்தியா சாவித்ரி. சாரி, நான் இல்ல சாவித்ரின்றத மாத்தி சொல்லிட்டேன். ஆமா, அது ஒண்ணும் தோஷம் இல்ல. त्वमेव சந்தியா காயத்ரி त्वं தேவி ஜனனி பரா। त्वमेव சந்தியா காயத்ரி त्वं தேவி ஜனனி பரா। अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव सन्ध्या गायत्री त्वं देवी जननी परा। अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव सन्ध्या गायत्री त्वं देवी जननी परा। अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव सन्ध्या गायत्री त्वं देवी जननी परा। त्वयैतद् धार्यते विश्वम्। त्वयैतद् धार्यते विश्वम्। त्वयैतद् धार्यते विश्वम्। त्वयैतत् सृज्यते जगत्। त्वयैतत् सृज्यते जगत्। त्वयैतत् सृज्यते जगत्। त्वयैतत् पाल्यते देवि। त्वयैतत् पाल्यते देवि। त्वयैतत् पाल्यते देवि। त्वमत्स्यन्ते च सर्वदा। त्वमत्स्यन्ते च सर्वदा। त्वमत्स्यन्ते सर्वदा। ஓகே, நான் அழுத்த மாட்டேன். त्वमत्स्यन्ते च सर्वदा। त्वमत्स्यन्ते च सर्वदा। தா இல்ல, சர்வதா. தா அழுத்த வேண்டாம், அவ்வளவுதான். தகாரம் அழுத்த வேண்டாம். அழுத்தத்தை. ஓகே ஓகே ஓகேண்ணா. त्वमत्स्यन्ते च सर्वदा। त्वमत्स्यन्ते च सर्वदा। त्वयैतद्धार्यते विश्वम्। त्वयैतद्धार्यते विश्वम्। त्वयैतद्धार्यते विश्वम्। त्वयैतत्सृज्यते जगत्। त्वयैतत्सृज्यते जगत्। त्वयैतत्सृज्यते जगत्। त्वयैतत् पाल्यते देवी। त्वयैतत् पाल्यते देवी। त्वयैतत् पाल्यते देवी। त्वमत्स्यन्ते च सर्वदा। त्वमत्स्यन्ते च सर्वदा। त्वमत्स्यन्ते च सर्वदा। त्वयैतद्धार्यते विश्वं त्वयैतत् सृज्यते जगत्। त्वयैतत् धार्यते विश्वं त्वयैतत् सृज्यते जगत्। त्वयैतत् धार्यते विश्वं त्वयैतत् सृज्यते जगत्। त्वयैतत् पाल्यते देवि त्वमत्स्यन्ते च सर्वदा। त्वयैतत् पाल्यते देवि त्वमत्स्यन्ते च सर्वदा। त्वयैतत् पाल्यते देवि त्वमत्स्यन्ते च सर्वदा। त्वयैतद्धार्यते विश्वं त्वयैतत् सृज्यते जगत्। त्वयैतत् धार्यते विश्वं त्वयैतत् सृज्यते जगत् त्वयैतत् धार्यते विश्वं त्वयैतत् सृज्यते जगत्। त्वयैतत् पाल्यते देवि त्वमत्स्यन्ते च सर्वदा। त्वयैतत् पाल्यते देवि त्वमत्स्यन्ते च सर्वदा। त्वयैतत् पाल्यते देवि त्वमत्स्यन्ते च सर्वदा। त्वयैतद्धार्यते विश्वं त्वयैतत् सृज्यते जगत् त्वयैतत् पाल्यते देवि त्वमत्स्यन्ते च सर्वदा। त्वयैतत् धार्यते विश्वं त्वयैतत् सृज्यते जगत् त्वयैतत् पाल्यते देवि त्वमत्यन्ते च सर्वदा। त्वयैतत् धार्यते विश्वं त्वयैतत् सृज्यते जगत् त्वयैतत् पाल्यते देवि त्वमत्यन्ते च सर्वदा। विसृष्टौ सृष्टिरूपा त्वं। विसृष्टौ सृष्टिरूपा त्वं। विसृष्टौ सृष्टिरूपा त्वं। स्थितिरूपा च पालने। स्थितिरूपा च पालने। स्थितिरूपा च पालने। तथा संहृतिरूपान्ते। तथा संहृतिरूपान्ते। तथा संहृतिरूपान्ते। जगतोऽस्य जगन्मये। जगतोऽस्य जगन्मये। जगतोऽस्य जगन्मये। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च பாதி சொல்றேன். விசృష్టौ सृष्टिरूपा त्वं। विसृष्टौ सृष्टिरूपा त्वं। विसृष्टौ सृष्टिरूपा त्वं। स्थितिरूपा च पालने। स्थितिरूपा च पालने। स्थितिरूपा च पालने। तथा संहृतिरूपान्ते। तथा संहृतिरूपान्ते। तथा संहृतिरूपान्ते। जगतोऽस्य जगन्मये। जगतोऽस्य जगन्मये। जगतोऽस्य जगन्मये। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने। तथा संहृति रूपान्ते जगतोऽस्य जगन्मये। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते ஜகதோஸ்ய ஜகன்மயே. நான் இந்த ஸ்லோகங்களை மறுபடியும் சொல்றேன். பிரம்மோவாச்ச விஸ்வேஸ்வரீம் ஜகத்தாத்ரீம் ஸ்திதி சம்ஹாரகாரிணீம் ஸ்தௌமி நித்ராம் பகவதீம் விஷ்ணோரதுலதேஜசः त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या गायत्री त्वं देवि जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।